అందరికీ నమస్కారం శుభప్రదమైన సుబ్రహ్మణ్య షష్ఠి అందరికీ సుబ్రహ్మణ్య షష్ఠి శుభాకాంక్షలు శ్రీ సుబ్రహ్మణ్య కరావలంబ స్తోత్రం ఆరోగ్యానికి వివాహానికి సంతానానికి సుబ్రహ్మణ్య స్వామి ఆరాధన ఎంతో విశిష్టమైనదిగా చెప్తారు సమస్త లోకాసుఖినో భవంతు అందరూ सुखशान्तु सन्तोषं उडुं कोसम् स्तोत्रं hmm. हे स्वामिनाथ करुणाकरीनबन्धो श्री पार्वती समुखपङ्कज पद्मबन्धो श्रीसादिदेवगणपूजितपादपद्मा वल्लीसनाथ मम देहि करावलम्बं देवाधिदेवनुतदेवगणाधिनाथ देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपादा देवर्षि नारदमुनीन्द्रसुगीतकीर्ते वल्लीसेनाथ मम देहि करावलम्बम् नित्या नदान निरताखिलरोगहारिन् तस्मात् प्रदानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूपा वल्लीसनाथ मम देहि करावलम्बं क्रौञ्चामरेन्द्रमदखण्डनशक्तिशूला पासादिशस्त्रपरिमण्डितदिव्यपाणे श्रीकुण्डलीसधृततुण्डशिखीन्द्रवाहा वल्लीसेनाथ मम देहि करावलम्बं देवाधिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् सूरं निहत्य सुरकोटिभिरीड्यमान वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डलसत्कवचाभिरामा हे वीरतारकजयामरबृन्दवन्द्या वल्लीसेनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्त परासनाथ वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् भक्त्वा तु मामवकलाधरकान्तकान्त्या वल्लीसेनाथ मम देहि करावलम्बम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याष्टकमिदं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति इति श्रीसुब्रह्मण्याष्टकं सम्पूर्णम्